శ్రీమట్లీనాదం ప్రణతోస్మి నిత్యం నమపల్లిదం ప్రణతోస్మి నిత్యం ప్రణతోస్మి నిత్యం నమపల్ళినాదం ప్రణతోస్మి నిత్యం నమీమట్లీనాదం ప్రణతోస్మి నిత్యం నమ ಶ್ರೀ ಮಟ್ಟಪಳ್ಳಿ ಮಟ್ಪಿಮಳಾಷ್ಟಕ ಮಟ್ಟಪಳ್ಳಿ ನಿವಾಸಾಯ ಮಧುರಾನಂದ ಶ್ರೀ ನಿವಾಸ ಮಧುರಾನಂದಿಣೇ ಮಗಾಯಜ್ಞಸ್ವರೂಪಾಯೀನೃಸಿಂಹ ಮಂಗಳ ಕೃಷ್ಣಣೀತಡಸ್ಥ ಸರ್ವಾಭೀಷ್ಟ ಶ್ರೀ ಪ್ರಹ್ಲಾದ್ರಿಯೂಪಾಯಸಿಂಹ ಮಂಗಳ कर्दस्तिराय धीराय गम्भीराय महात्मने सर्वारिष्टविनाशाय श्रीनृसिंहाय मङ्गलम् ऋक््यजुःसामरूपाय मन्त्रारूढाय धीमते श्रितानां कल्पवृक्षाय श्रीनृसिंहाय मङ्गलम् गुहासाय गुह्याय गुह्यविद्यास्वरूपिणे गुहरान्ते विकाराय श्रीनृसिंहाय मङ्गळम् श्री बल्य त्रिमध्यस्थाय निदगे मधुरागे च सुखप्रादाय देवाय श्री नृसिंहाय मङ्गलम् ताबनीय रगस्याय विनाशिने ताब विनासिने नाधानां परिजाताय श्री नृसिंहाय मङ्गलम् राज्य लक्ष्मीया समादाय रागद्वेव विष विनाशने मट्टपळ्ळिनिवासाय श्रीनिवासाय मङ्गलम् मट्टपल्लिनिवासाय श्रीनिय मङ्गलम् मुखो नृसिंहतसाधनेन प्रोक्तं मङ्गलमात्पुदं यः पठेत् श्रद्धया भक्त्या सर्वभावै प्रमुष्यथे श्रीमट्टपल्लिमहात्म्यम् येगमेव क्षेत्रम् मट्टपल्लिक्षेत्रम् नान्यक्षेत्रम् मट्टपल्लिदुल्यम् मट्टपल्लिनिवासाय मधुरानन्दरूपिणे मगायज्ञस्वरूपाय श्रीनृसिंहाय मङ्गलम् कृष्णभेटीतटस्थाय ता सर्वाभीष्टप्रदायिने प्रह्लादप्रियारूपाय श्रीनृसिंहाय मङ्गलम् करस्तिताय धीराय गम्भीराय महात्मने सर्वारिष्टविनाशाय श्रीनृसिंहाय मङ्गलम् ऋग्यजःसामरूपाय मन्त्रारूढाय तिमते श्रुतानां कल्पवृक्षाय श्रीनृसिंहाय मङ्गलम् गुहाशयाय गोह्याय गोह्यविद्यास्वरूपिणे गुहरान्ते विहाराय श्रीनृसिंहाय मङ्गलम् श्रीवल्यत्रिमध्यस्थाय निदये मधुराय च सुगप्रदाय देवाय श्रीनृसिंहाय मङ्गलम् तपनीयरगस्यायथापद्रयविनासिने नाथानाम् पारिजाताय श्रीनृसिंहाय मङ्गलम् राजलक्ष्म्याः समेधाय रागवेशविनासिने मट्टपल्लिनिवासाय श्रीनृसिंहाय मङ्गलम् मुखो नृसिंहदासेन प्रोक्तम् मङ्गलमत्पुतम् यप्पडे श्रद्धया भक्त्या सर्वभावै प्रमुच्यथ श्रीमट्टपल्लिमहात्म्यम् एकमेव क्षेत्रम् मट्टपल्लिक्षेत्रम् नान्यच्छेत्रम् मट्टपल्लिदुल्ल्यम् प्रह्लादवरदम् श्रेष्ठम् राज्यलक्ष्म्या समन्वितम् पुत्रार्तां भार्तभे देवं मट्टवल्यादिवं हरिं कदं देहि गदं देहि गदं देगि भरद्वाजहृदयान्ते वासिनं वासवानुजं पुत्रार्तं भात्वभेदेवं मट्टवल्यादिवं हरिं कदं देहि कदं देहि कदं धेगि कशरोण्याभूजितं नित्यं सर्वकामादुघं हरिम् पुत्रार्थं प्रार्थये धेवम् अट्टबळ्ळादिवं हरिं कदं देहि कदं धेहि कदं धेहि महायज्ञस्वरूपं तं गुहायां नित्यवासिनं पुत्रार्थं भार्थये धेवम् अट्टबल्ल्यादिदम् हरिं कदं देहि कदं धेहि कदं धेहि कृष्णद्धीरविकारं तं कृष्णां रक्षितवान् यः स्वयम् पुत्रार्थं भ्रार्तये देवं अट्टवल्ल्यादिवं हरिं कदं देहि कदम् धेहि कथं धेग् नित्यवासप्रियं परम् पुत्रार्थं भ्रार्तये देवं अट्टवल्लादिवं हरिं कदं देहि कदम् देहि कदम् धेग् चक्रिणाभोजितम् सम्यक् चक्रिणम् सर्वतोमुखम् पुत्रार्थं प्रार्थये देवं मटवल्यादिवं हरिं कदम देहि कदम देहि कथम धेहि योगानन्दं नित्यानन्दं निगम आगम सेवितं पुत्रार्थं देवं मटवल्यादिवं हरिं कदम देहि गतम देहि कथम धेहि श्रीनृसिंहं हृद्याद्वा मुखोर्नृहरिणा कृतम् ये पडन्त्यष्टकं नित्यम् इष्टप्राप्तिभविष्यथे श्रीनृसिंहं हृद्याद्वा मुखोर्नृहरिणा कृतम् ये पडन्त्यष्टकं नित्यम् मम इष्टप्राप्तिर्भविष्यथे